सर्वेभ्यः स्वागतं। संस्कृतसप्ताहस्य शुभकामना सर्वेभ्यः। संस्कृतसप्ताहे सप्तसङ्कल्पाः अस्ति। अत्र वयं जानीमः किं किं सङ्कल्पः करणीयः इति। प्रथमे अहं पठामि। यस्य श्रवणमात्रेण शुद्धं भवति मानसं, कर्णानन्दकरं नित्यं संस्कृतं श्रूयते मया। रसालं मधुरं सत्यं शास्त्रपूतं हितं मृदु, प्रीतिदं प्रेरकं नित्यं संस्कृतं भाष्यते मया। उत्साहवर्धकं कान्तं वीर्यबुद्धिप्रचोदकं काव्यशास्त्रमयं नित्यं संस्कृतं पठ्यते मया। सरलं मानकं शुद्धं गुणालङ्कृतिभूषितं सौहार्दजनकं नित्यं संस्कृतं लिख्यते मया। संस्कृते वर्तते ज्ञानं विज्ञानं च महोन्नतं, मोदेन श्रद्धया नित्यं संस्कृतं ज्ञायते मया। पुण्यदा शान्तिदाश्चैव संस्कृतस्य गिरः खलु, आनन्ददायकं नित्यं संस्कृतं ध्यायते मया। सदाचारप्रदं पूतं धर्मसंस्कृतिबोधकं लोकोत्कर्षकरं नित्यं संस्कृतं धार्यते मया। एवं रूपेण सप्तसङ्कल्पः करणीयः अस्ति अस्मिन् संस्कृतसप्ताहे। पुनः एकवारं संस्कृतसप्ताहस्य शुभकामना सर्वेभ्यः। नमस्कारः, धन्यवादः, राम राम।